दधातुः। ॐ शान्तिः शान्तिः शान्तिः। जी हरिः ओम पवित्रो अस्थोर्वैष्णव्योर्सविर्तुवः प्रसवः उत्पन्यमा छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपूतः पुनः तक्षकेयं। थोड़ा सा लड्डू दऽ दियौ पंचामृतमे, गुड़ नहि अछि तऽ। थोड़ा सा तोड़ि कऽ ओहिमे दियौ। दीपके प्रज्वलित करियौ। एम्हर दियौ ने तब ने। हरिः ओम। ॐ अग्निर्ज्योति ज्योतिः अग्निः स्वाहा, सूर्यो ज्योति ज्योतिः सूर्यो स्वाहा, अग्निर्वर्चो ज्योतिर्वर्च स्वाहा। हाथमे अक्षत पुष्प लियौ। अक्षत। हाथ जोड़ू और दीप के प्रणाम करू। भो दीपदेव स्वरूपस्त्वं कर्म साक्षी हविघ्नकृत, यावत् कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। बोल ॐ भूर्भुवः स्वः दीपस्थ देवेभ्यो नमः, पूजयामि ध्यायामि तथा नमस्कारं करोमि। दीप के पास में रखिए। फल के धो लियौ। हाथमे अक्षत पुष्प लऽ कऽ गणेश भगवान, प्रत्यक्ष महादेव, सूर्यादि पंचदेवता, सब देवताके ध्यान करैत हुनकासँ कहियौ, हे परमात्मा, हे प्रभु, समस्त ग्रामके कल्याणार्थ जे काम करै लए जा रहल छी, एहिमे कोइ भी विघ्न बाधा नहि आबै और ई कामके अपने प्रभु सम्पादन करियौ। एहि तरहके भावनाके साथमे स्वस्ति वाचा। हरिः ओम। स्वस्ति न इन्द्रो बृहस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्तिरक्ष अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। बृहदस्वां मरुतः पृश्निमातरः, शुभं जावानो विदधे कुजग्मयः, अग्निजिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवसागमन्निह, भद्रं कर्णभिः शृणुयाम देवा, भद्रं पश्येर्मार्भिर्जत्राः, स्थिरङ्गे तुक्त्वा वंशस्तनुभृषेमहि देवहितं जदायुः, शतमिन्नो शरदो अन्ति देवा, यथा नक्षत्राचरसं तनूनां पुत्रासु यत्र पितरो भवन्ति, मानो मध्यारिखता युगन्तः, अदितिद्योः अदितिरन्तरिक्ष मदितिर्माता सपिता सपुत्रः, विश्वे देवाः अदितिः पञ्चजना, अदितिजातमदितिर्जन्वितं, द्योः शान्ति अन्तरिक्षकं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः, ततो ततः समीहते ततो नो अभयं कुरु, सन्नः कुरु प्रजाभ्यो अभयं न पशुभ्यः, सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः, श्रीलक्ष्मीनारायणाभ्यां नमः, श्री उमामहेश्वराभ्यां नमः, वाणीहिरण्यगर्भाभ्यां नमः, शचीपुरन्द्राभ्यां नमः, मातृपितृचरणकमलेभ्यो नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्रह्मणेभ्यो नमः। ॐ बुद्धिसिद्धिसहिताय श्रीमन्महागणाधिपतये नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णका, लम्बोदरश्च विकटो विघ्ननाशो विनायक, धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः, द्वादशेतानि नामानि य पठेक्ष शृणुयादपि, विद्यारम्भे पूजां च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटेश्चैव विघ्नतस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अभीष्टार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमः।